करिष्ये लंकर्षाराधनं करिष्ये आगृते धावति पवित्रे परेच्यते उक्थैर्यज्ञैर् वर्धते आपो वायं सर्वं विश्वा भूतान्यापः प्राणावापः पचवा आपो नमापो अमृतमापः सम्राडापो विराडापः स्वराडापः छन्दाकुश्यापो ज्योतिकुश्यापो तेजोकुश्यापो सत्यवापः सर्वा देवता आपो भूर्भुवस्सुवरापो ओम गंगे च जमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी योधलेऽस्मिन् सन्निधिं कुर्वायान्तु श्रीदेवी पूजार्थं दुर्दक्षेकारकाः कलशोदकेन पूजा द्रव्यान् सम्प्रोक्ष्य देवीं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य ध्यानं नित्यानन्दकरे वराभयकरे सौन्दर्यरत्नाकरे निर्धोताखिलघोरपावनकरे प्रत्यक्षमाहेश्वरे प्रालेयाचलवंशपावनकरे काशीपुराधीश्वरे भिक्षां देहि कृपावलम्बनकरे माता अन्नपूर्णेश्वरी अन्नपूर्णा माता की अन्नपूर्णा माता की अन्नपूर्णा माता की ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि आभोष्ठामयोः हस्तानुर्जेतधातनमहेरणाय रक्षते पशुतमोरः तस्य भारयते हनहारिरवमातरः तस्मानङ्गमामवः यस्य क्षयायन्मधा आपोदनयधातनः शुद्धोदकस्नानं समर्पयामि स्नानान्ते आचमनीयं समर्पयामि वस्त्रार्थे अक्षतां समर्पयामि सुमङ्गलेरियं वधूरिमाकुं समेत पश्यदा सौभाग्यमस्ये दत्त्वायाधास्तं विपरेतना सकञ्जुकपरिधारवस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि हरिद्रं च भयानीतं देवी कल्याणदायिनी सौभाग्यवर्धनं दिव्यं ददामि हरवल्लभे हरिद्रं समर्पयामि कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं महादेवी तुभ्यं दास्यामि सुन्दरी कुङ्कुमविलेपनं समर्पयामि अथ पुष्पैः अक्षतैः पूजयामि ह्रीङ्गारासनगर्भिदालर्दिघां सौः क्लीङ्गलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरदधाधौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां सद्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकरां श्रीचक्रसञ्चारिणीम् ओम त्रिपुरसुन्दर्यै नमः हृदयदेव्यै नमः शिरोदेव्यै नमः जिघादेव्यै नमः कवचदेव्यै नमः नेत्रदेव्यै नमः अस्त्रदेव्यै नमः कामेश्वर्यै नमः भगवानिन्यै नमः नित्यक्लिन्नायै नमः भैरुण्यै नमः वह्निवासिन्यै नमः महाभद्रेश्वर्यै नमः जुवधोत्यै नमः त्रितायै नमः कुलसुन्दर्यै नमः नित्यायै नमः नीलपताकायै नमः विजयायै नमः सर्वमङ्गलायै नमः ज्वालामालिन्यै नमः चित्तायै नमः महानित्यायै नमः परमेश्वर परमेश्वर्यै नमः मित्रेशमये नमः षष्ठीशमये नमः उद्दीशमये नमः जर्यानाथमये नमः लोपामुद्रमये नमः अगस्त्यदेवमये नमः मनोदेवमये नमः कालतापनमये नमः धर्मचार्यमये नमः मुक्तकेशेश्वरमये नमः दीपकलानाथमये नमः विष्णुदेवमये नमः प्रभाकरदेवमये नमः तेजोदेवमये नमः मनोजदेवमये नमः कल्याणदेवमये नमः वासुदेवमये नमः रत्नदेवमये नमः श्रीरामनन्दमये नमः निमासिद्धे नमः लघिमासिद्धे नमः गरिमासिद्धे नमः महिमासिद्धे नमः प्राप्तिसिद्धे नमः ईजित्वसिद्धे नमः वशित्वसिद्धे नमः प्राकाम्यसिद्धे नमः भक्तिसिद्धे नमः इच्छासिद्धे नमः परमकामसिद्धे नमः कामेश्वर कामेश्वर्यै नमः गौमार्ये नमः वाराह्ये नमः वैष्णव्ये नमः माहेन्द्रिये नमः चामुण्डाय नमः महालक्ष्मी नमः सर्वसंघोभिन्ये नमः सर्वभिद्राविन्ये नमः सर्वाकर्षिण्ये नमः सर्ववशङ्कर्ये नमः सर्वोन्मादिन्ये नमः सर्वमहाङ्कुशायै नमः सर्वघेजर्ये नमः सर्वबीजायै नमः सर्वयोन्ये नमः सर्वत्रिखण्डाय नमः त्रैलोक्य नमोहर चक्रस्वामिन्ये नमः प्रकटयोगिन्ये नमः कामाकर्षिण्ये नमः बुद्ध्याकर्षिण्ये नमः अहङ्काराकर्षिण्ये नमः शब्दाकर्षिण्ये नमः स्पर्शाकर्षिण्ये नमः रूपाकर्षिण्ये नमः रसाकर्षिण्ये नमः गन्धाकर्षिण्ये नमः चित्ताकर्षिण्ये नमः धैर्याकर्षिण्ये नमः श्रुत्याकर्षिण्ये नमः नामाकर्षिण्ये नमः बीजाकर्षिण्ये नमः सर्वदा परिपूरक चक्रस्वामिन्ये नमः गुप्तयोगिन्ये नमः अनङ्गकुसुमायै नमः अनङ्गमेखलाय नमः अनङ्गमदनाय नमः अनङ्गमदनातरायै नमः अनङ्गमेखलाय नमः अनङ्गमदनाय नमः अनङ्गमदनातरायै नमः अनङ्गरेखायै नमः अनङ्गवेगिन्ये नमः
अनंगांगुजाय नमः अनंगमालिन्ये नमः सर्वसंशोधनचक्रस्वामिने नमः गुप्तधरयोगिन्ये नमः सर्वसंशोभिन्ये नमः सर्वविद्राविन्ये नमः सर्वाघृजिन्ये नमः सर्वाह्लादिन्ये नमः सर्वदम्मोहिन्ये नमः सर्वस्तंभिन्ये नमः सर्वजृंभिन्ये नमः सर्वभजंकर्ये नमः सर्वरंजन्ये नमः सर्वोन्मादिन्ये नमः सर्वार्थसाधिकायै नमः सर्वसंपत्तिपूर्ण्ये नमः सर्वमंत्रमये नमः सर्वद्वंदक्षयंकर्ये नमः सर्वसौभाग्यदायकचक्रस्वामिने नमः संप्रदायोगिन्ये नमः सर्वसिद्धिप्रदाय नमः सर्वप्रियंकर्ये नमः सर्वमंगलकारिण्ये नमः सर्वकामप्रदाय नमः सर्वदुःखविमोचन्ये नमः सर्वमृत्यु प्रशमन्ये नमः सर्वविघ्ननिवारण्ये नमः सर्वांगसुन्दर्ये नमः सर्वसौभाग्य दायिन्ये नमः सर्वार्थसाधकचक्रस्वामिने नमः कुलोत्तीर्णयोगिन्ये नमः सर्वज्ञाय नमः सर्वशक्त्यै नमः सर्वैश्वर्यप्रदायिन्ये नमः सर्वज्ञानमये नमः सर्वव्याधिविनाशिन्ये नमः सर्वाधारस्वरूपायै नमः सर्वपापहराय नमः सर्वानन्दमये नमः सर्वरक्षास्वरूपिण्ये नमः सर्वेप्सितफलप्रदाय नमः सर्वरक्षाकरचक्रस्वामिन्यै नमः निगर्भयोगिन्यै नमः भजन्ये नमः कामेश्वर्ये नमः मोदिन्ये नमः विमलायै नमः अरुणायै नमः जैन्ये नमः सर्वेश्वर्ये नमः कौलिन्ये नमः सर्वरोगहरचक्रस्वामिन्ये नमः रहस्ययोगिन्ये नमः बालिन्ये नमः चापिन्ये नमः पाशिन्ये नमः अंकुशिन्ये नमः महाकामेश्वर्ये नमः महाभद्रेश्वर्ये नमः महाभगमालिन्ये नमः सर्वसिद्धिप्रदचक्रस्वामिन्ये नमः अतिरहस्ययोगिन्ये नमः श्री श्री महाभट्टारिकायै नमः सर्वानंदमय चक्रस्वामिन्यै नमः परापर रहस्ययोगिन्यै नमः त्रिपुरायै नमः त्रिपुराश्रियै नमः त्रिपुरेश्यै नमः त्रिपुरसुन्दर्यै नमः त्रिपुरवासिन्ये नमः त्रिपुरमालिन्ये नमः त्रिपुरासिद्धये नमः त्रिपुराम्बाय नमः महात्रिपुरसुन्दर्यै नमः महामहेश्वर्यै नमः महामहाराज्ञै नमः महामहाशक्त्यै नमः महामहागुप्ताय नमः महामहानन्दायै नमः महामहास्कन्धायै नमः महामहाशयायै नमः महामहाश्रीचक्रनगर साम्राज्ञि नमस्ते नमस्ते नमः भवस्य देवस्य पत्नी नमः शर्वस्य देवस्य पत्नी नमः ईशानस्य देवस्य पत्नी नमः पशुपतेर्देवस्य पत्नी नमः रुद्रस्य देवस्य पत्नी नमः उग्रस्य देवस्य पत्नी नमः देवस्य देवस्य पत्नी नमः महतो देवस्य पत्नी नमः अन्नपूर्णायै नमः अन्नपूर्णायै नमः जुवाय नमः देव्यै नमः भीमायै नमः पुष्ट्यै नमः सरस्वत्यै नमः दुर्वज्ञाय नमः पार्वत्यै नमः दुर्गाय नमः धर्मान्यै नमः जुवल्लभाय नमः वेदवेद्याय नमः महाविद्या नमः विद्यादात्रे नमः विशारदाय नमः कुमार्यै नमः त्रिपुराय नमः बालाय नमः लक्ष्मी नमः श्रीये नमः भवान्यै नमः विष्णुजनन्यै नमः ब्रह्मादिजनन्यै नमः गणेशजनन्यै नमः शक्त्यै नमः कुमारजनन्यै नमः शुभाय नमः भोगप्रदाय नमः भगवत्यै नमः भक्ताभीष्टप्रदाय नमः भवरोगहराय नमः भव्याय नमः शुभ्राय नमः सर्वमङ्गलाय नमः भवान्यै नमः चञ्चलाय नमः गौर्यै नमः चारु चंद्रकलाधराय नमः विशालाक्षय नमः विश्ववात्रे नमः विश्ववन्द्याय नमः विशालासिन्ये नमः आर्याय नमः कल्याणनिलयाय नमः रुद्राण्यै नमः कमलासनायै नमः शुभप्रदाय नमः शुभायै नमः आनन्दाय नमः वृत्तपे नमः जोधराय नमः अम्बाय नमः संहारवधन्ये नमः वृणान्ये नमः सर्वमङ्गलाय नमः विष्णुसंसेवितायै नमः सिद्धाय नमः ब्राह्मण्ये नमः सिद्धाय नमः गुरुदेवाय नमः परमानन्दाय नमः शान्तिये नमः परमानन्दस्वरूपिण्ये नमः परमानन्दजनन्ये नमः पराय नमः आनन्दप्रदायिने नमः परोपकारनिरताय नमः परमाय नमः भक्तवत्सलाय नमः पूर्णचन्द्रभवदनाय नमः पूर्णचन्द्रनिभांशुकाय नमः शुभलक्षण आसन्नाय नमः शुभानंद गुणार्णवाय नमः शुभ सौभाग्यनिलये नमः शुभ्राय नमः रतिप्रियाय नमः चंडिकाय नमः चंडमथन्ये नमः चंडमुंडव्यासिन्ये नमः मार्तांड नयनाय नमः साध्ये नमः चंद्राग्नियुग नयनाय नमः सत्ये नमः पुंडरीकहराय नमः पूर्णाय नमः पुण्यदाय नमः पुण्यरूपिण्ये नमः मायातीताय नमः श्रेष्ठभजाय नमः श्रेष्ठधर्मात्मवन्दिताय नमः सृष्टिये नमः संगरहिताय नमः सृष्टिहेतवे नमः कवृते नमः वृषारूढाय नमः शूलहस्ताय नमः स्थिते संहारकारिणे नमः मंदस्मिताय नमः स्कन्दमात्राय नमः शुद्ध चित्ताय नमः मनुस्थिताय नमः भगवत्यै नमः दक्षाय नमः दक्षाध्वरविनाशिन्ये नमः सर्वार्थदात्रे नमः सावित्र्ये नमः सदाशिव कुटुम्बिन्ये नमः नित्यसुन्दर सर्वांग्ये नमः सच्चिदानन्दरूपिण्यै नमो नमः नानाविध परिमलपत्र पुष्प अक्षदान समर्पयामि चामन्तिका बकुल चंपक पाटलाब्ज पुन्नागजाजकरवीर रसाल पुष्पैः बिल्व प्रवाद तुलसीदल मल्लिकाभिस्त्वां
पूजयामि जगदेश्वर परमेश्वरी नानाविध परब्रह्मत्र पुष्पाक्षदान समर्पयामि धूपं हन्तारं नदनस्य नन्दयेस्यै स्वाङ्गैरणङ्गोज्ज्वलैर्भृङ्गावलनीलकुन्तलधरैर् बध्नादितस्याजयं तानीमानि तवामगोमदरलान्यामोदलीला गृहान् न्यामोदायितशाङ्गगुग्गुलघृतैर्धूपैरहं धूपये धूपमाघ्रापयामि दीपं भज ओम आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हरिण्मयीं लक्ष्मीं जातवेदो ममावः श्रीबन्धर्घजामि धूपदीपानन्तरं सुधाजमनिं समर्पयामि జాగ్రత్త మీకు జాగ్రత్త చెప్పి నేను వచ్చేది సార్ దీపం బదులు హారతి ఇచ్చావు ఒత్తి బదులు కర్పూరం ఇచ్చావు అంటున్నా లైట్ బంద్ చేయాలా బంద్ చేయాలా అది మూట పెట్టాలి నైవేద్యం పైన మూట పెట్టాలి
दुर्गा माता की जय। बोलो कनक दुर्गा माता की, अन्नपूर्णा माता की, चंडी माता की। ओम धातवेदसे तदपाम सोम मराते यतो निदहात वेदः सरः परषत दुर्गान विश्वानावे वसुन्धन्तरितात्यग्निः तामग्निपरनादपदात्मनन्ते वैरोदरीं कर्मफलेषु जुष्टां दुर्गां देवीं उदरणमहं प्रपद्ये सुदरदुदरसे नमः। अग्ने त्वं वारजानव्यो अस्मान् स्वस्तिभिरतु दुर्गान् विश्वाः पुष्टपृथ्वी बहुलानुर्वे भवातोकायतरया गिरिजोः विश्वारणो दुर्गः जातवेदस्सन्धन्ननावातरितातपरिषे अग्नेत्रमणमर्धा कृणानो अस्माकं बोध्यविदातनूनां प्रतराजितकुंसहवानमुग्रमग्नगुहो वै परमात्सतस्तादुदरः परदुर्गान् विश्वाक्षामद्देव अतुदरितात्यग्नेः प्रत्नोर्गमेद्योद्धरेणनाच्च दत्से स्वान्ताग्नेधर्मं विप्रयस्वात्मभ्यन्दतो भगमागिरस्व गोभिर्दुष्टमयि दोनिषिक्तं दवेन्द्र विष्णोरुणसञ्चरेमानागस्य पृष्ठमृतं वदानो वैष्णवीं लोकहिमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ओं महादेवी विद्महे ह्रीं नवाक्षर्यै च धीमहि क्लीं तन्नश्चण्डीः प्रचोदयात्। चण्डी ललिता परमेश्वर्यै नमः। तव पादारविन्दयोः वेदोक्तिदिवस्वर्णमन्त्रपुष्पाक्षताञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापो हम पापकर्माहं पापात्मा पापसम्भवी। त्राहि मां कृपया देवी शरणागतवत्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी। आत्म प्रदक्षिण नमस्कारान् समर्पयामि। हे देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्ड नायके महाकाली महालक्ष्मी सरस्वती बाला त्रिपुर सुंदरी राजराजेश्वरी अन्नपूर्णायै नमः। स्वेदुर्वेदसे वमुधारयाग्निमेले पुरोहितं यज्ञस्य देवमृत्युजं मोहतारं रत्नदातमं विधेत्वोर्जेत्वा वाजवस्थो वाजवस्थ देवोपस्विदा प्रार्पयतु श्रेष्ठतमाय कर्मणे अग्नायाहि वेदजे गृणालो हव्यदातये निहोदातस्य परिहिते शिन्नो देवीरभिष्टयापो भवन्तु विदयेशयोरभिस्रवन्तु नः। छत्रमाच्छादयामि चामराभ्यां विजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयम् अश्वानारोहयम् गजानारोपचार देवोपचार शक्तिपुजार भक्तिपुजार पूजां समर्पयामि। यस्या स्मृत्यात् नामोक्त्यात् पूजा क्रियादिषु नूनं सम्पूर्णाय सद्यो वन्देत भक्षितं मन्त्रेण क्रियायणं भक्तेनं सुरेश्वरे यत्पूरितं मया देव परिपूर्णं तदस्तु मे अनेन। चतुर्थे दिवसे प्रातःकाल गाय अन्नपूर्णारूपाध्यानावाहनादि षोडशोपचार पूजा भगवती सर्वात्मजा सर्वं श्री अन्नपूर्ण देवता दिव्य चरणारविंदार्पणमस्तु। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यः त्राहिनो दुर्गे देवी नमोस्तुते। कनक दुर्गा माता की, अन्नपूर्णा माता की। ఇంకా శతమానం భవతిరదాయ పురుషశతేంద్రియాయుషేంద్రియ ప్రతిష్టతి।